प्रधानमंत्री नरेंद्र मोदी अबुधाबेः कुमारः च आर्थिकसहयोगित्वम् अतोपि सुदृढीकर्तुम् आभासीयमाध्यमेन सम्मेलनं विधास्यतः द्वयोः देशयोः मध्ये द्विपाक्षिकव्यापारनिवेशयोः च अधिकस्थैर्यं कल्पयते। प्रधानमंत्री नरेंद्र मोदी अद्य आभासीय माध्यमेन महाराष्ट्रे ठाणे दिवा इत्येतयोः सम्पृक्तकर्तृद्वयम् अतिरिक्तं रेलमार्गं राष्ट्राय समर्पयिष्यति। ठाणे दिवा इत्येतं संयोजनपर रेलमार्गं निमित्तं निर्माणे प्रायः 620 कोटि रूप्यकाणां व्ययः अभवत्। उत्तर प्रदेशस्य विधानसभायाः तृतीयचरणे पंजाब राज्ये च एकस्मिन् एव चरणे भूयमानस्य निर्वाचनप्रचारस्य अद्य अन्तिमो दिवसः। सर्वेषां दलानां नेतारः प्रचारकाः च भृशं प्रयतमानाः सन्ति। विदेश मंत्री डॉक्टर एस जयशंकरः अद्य जर्मनी फ्रांस देशयोः 6 दिनात्मिकायां यात्रायां गमिष्यति। जर्मनी यात्रावधौ असौ म्यूनिक् सुरक्षा सम्मेलने भागं ग्रहीष्यति। डॉक्टर जयशंकरः सम्मेलने विदेश मंत्रिभिः अन्यशिष्टमण्डलैः सह द्विपक्षीयोपवेशनम् अपि करिष्यति। अथ च क्रीडावार्तासु भारत वेस्ट इंडीज देशयोः मध्ये तिसॄणां 20-20 स्पर्धानां श्रृंखला द्वितीया क्रीडा अद्य कोलकातायां प्रथमा स्पर्धा भारतीय दलेन विजितम् आसीत्। एतां स्पर्धां विजित्य भारतीय दलं श्रृंखलां जेष्यति। अभिवादये, अहमस्मि मुकुलः द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। भारतं संयुक्त अरब अमीरातं च अद्य व्यापक आर्थिक सहभागिता संधये CEPA इत्येतस्मै अद्य उपवेशनं करिष्यति। दृश्यश्रव्य परान्तर्जालीय माध्यमेन आयोज्यमाने एतस्मिन् उपवेशने प्रधानमंत्री नरेंद्र मोदी, अबुधाबी राजकुमारः शेख मोहम्मद बिन जायद अल नाहयान इत्येषः अपि सम्मिलितौ भविष्यतः। विदेश मंत्रालयः शिखर सम्मेलनस्य घोषणां कुर्वन् उक्तवान् यत् CEPA इत्येतस्मै व्यापकार्थिक सहभागिता संधये वार्ता गतवर्षस्य सेप्टेम्बर् मासात् आरब्धा तथा च इदानीम् एषा समाप्ता जाता। विदेश मंत्रालयेन इदमपि उक्तं यत् व्यापकार्थिक सहभागिता संधेः माध्यमेन उभयोः देशयोः मध्ये व्यापार निवेश सेवादीनां क्षेत्राणां विस्तारः भविष्यति। ध्यानास्पदं तथ्यमिदं यत् संयुक्त अरब अमीरातं भारतस्य तृतीयं बृहत्तमं व्यापारिक सहभागी अस्ति। प्रधानमंत्री नरेंद्र मोदी अद्य आभासीय माध्यमेन महाराष्ट्रे ठाणे दिवा इत्येतयोः सम्पृक्तकर्तृद्वयम् अतिरिक्तं रेलमार्गं राष्ट्राय समर्पयिष्यति। प्रधानमंत्री एतस्मिन् अवसरे एका जनसभा अपि सम्बोधयिष्यति। एतत् अनन्तरं असौ मुंबई नगरस्य उपनगरीय रेलयानाय हरित पताकां प्रदर्शयिष्यति। ठाणे दिवा इत्येतं संयोजनपर रेलमार्गं निमित्तं निर्माणे प्रायः 620 कोटि रूप्यकाणां व्ययः अभवत्। एतैः रेलमार्गैः नगरे 36 नूतनोपनगरीय रेलयानानि चालयिष्यन्ति। उत्तर प्रदेश विधानसभा निर्वाचनस्य तृतीय चरणस्य प्रचारस्य अद्य अन्तिम दिनम् अस्ति। अद्य सायं प्रचारः स्थगयिष्यति। उत्तर प्रदेशे तृतीय चरणस्य मतदानं फेब्रुवरी 20 भविष्यति। एतस्मिन् दिवसे 16 जनपदानां 59 आसनेषु प्रातः 7 वादनात् सायं 6 वादनपर्यन्तं मतदानं भविष्यति। तृतीय चरणे हाथरस, फिरोजाबाद, एटा, कासगंज, मैनपुरी, फरूखाबाद, कन्नौज, इटावा, औरैया, कानपुर देहात, कानपुर नगर, जालौन, झांसी, ललितपुर, हमीरपुर, महोबा इत्येतेषु जनपदेषु मतदानं भविष्यति। विदेश मंत्री डॉक्टर एस जयशंकरः अद्य जर्मनी फ्रांस देशयोः 6 दिनात्मिकायां यात्रायां गमिष्यति। जर्मनी यात्रावधौ असौ म्यूनिक् सुरक्षा सम्मेलने भागं ग्रहीष्यति। डॉक्टर जयशंकरः सम्मेलने विदेश मंत्रिभिः अन्यशिष्टमण्डलैः सह द्विपक्षीयोपवेशनम् अपि करिष्यति। डॉक्टर एस जयशंकरः हिंद प्रशांत क्षेत्र संबद्धे
एकस्मिन् चर्चासत्रे अपि भागं ग्रहीष्यति। विदेशमन्त्री सम्मेलनात् अतिरिक्तं स्वतन्त्रतायाः अमृत महोत्सव कार्यक्रमस्य चर्चाम् अपि करिष्यति। एते कार्यक्रमाः म्यूनिखे भारतीय महावाणिज्य दूतावासेन अथ च प्रेक्षकानुसन्धान संस्थानेन आयोजयिष्यते। डॉक्टर जयशंकरः स्वीय यात्रायाः द्वितीय चरणे फेब्रुवरी मासस्य 20 दिनाङ्के पेरिसे फ्रांस देशस्य विदेशमन्त्रिणा जियां-यव्स ली ड्रायन इत्येतेन सह द्विपक्षीयोपवेशनं करिष्यति। डॉक्टर जयशंकरः फ्रांसस्य अन्ताराष्ट्रिय सम्बन्ध संस्थाने व्याख्यानम् अपि दास्यति। देशे कोरोना विरुद्धं प्रवर्तमानस्य सूच्यौषध प्रयोगाभियानस्य अन्तर्गतं साम्प्रतं यावत् 74,100,कोटिमिता सूच्यौषधमात्राः प्रदत्ताः। केन्द्रीय स्वास्थ्य मन्त्रालयेन संसूचितं यत् गतदिवसे सायं 7 वादनपर्यन्तं 37,00,000तोऽप्यधिकाः सूच्यौषधमात्राः प्रदत्ताः सन्ति। 15 वर्षतः 18 वर्षस्य किशोरेभ्यः अधुना यावत् 29,00,000,500,000,000 अधिकाः सूच्यौषधः प्राथम्येन प्रयुक्ताः। 2022 अर्थात् अस्य वर्षस्य नीट MDS परीक्षायाः तिथिः 6तः 8 सप्ताहं यावत् वर्धिता। पूर्वम् एषा परीक्षा अग्रिममासस्य 6 दिनाङ्के निर्धारिता आसीत्। स्वास्थ्य मन्त्रालयेन कथितं यत् यूनाइटेड डॉक्टर फ्रंट एसोसिएशन इति संस्थानेन MDS आवेदकैः परीक्षायाः तिथिं प्रत्यावर्तयितुम् अनुरोधाः प्राप्ताः। मन्त्रालयेन उक्तं यत् MDS पाठ्यक्रमेषु प्रवेशपात्रतायै अनिवार्य आवर्ति प्रशिक्षुतां पूरयितुम् अन्तिमतिथिः 1 मासं यावत् वर्धिता। भारतीय जनता पार्टी इत्येतस्य दलस्य राष्ट्रीयाध्यक्षेण JP नड्डावर्येण मणिपुरे स्वदलस्य निर्वाचनसङ्कल्पपत्रं प्रदत्तम्। एतस्मिन् अवसरे तेनोक्तं यत् मणिपुरराज्यं साम्प्रतम् अस्थिरतायाः कृते न ज्ञायते। साम्प्रतं तु मणिपुरस्य अभिज्ञानं विकासाय सुशासनाय च भवति। तेन इदमपि उक्तं यत् भाजपादलं राज्ये आगामि 5 वर्षेषु किं किं कर्तुम् इच्छति एतत् ज्ञात्वा एव एतत् निर्वाचन संकल्पपत्रं प्रदत्तम् अस्ति। This manifesto is not a piece of paper. This manifesto means commitment of Bharatiya Janata Party in the next 5 years to do in Manipur. This we have to understand. Empowering of the women. This is the focus area. Empowering of the women, empowering of the youth, empowering of these farmers, and supporting the poor, marginal, deprived people who are the left outs. They are being strengthened. That is the focus area. The area of focus will be infrastructure, health, education. These are the areas where we are going to focus and go forward. उत्तर प्रदेश विधानसभा निर्वाचनस्य उष्णता संपूर्ण राज्ये अनुभूयते। अमित शाहः, योगी आदित्यनाथः च जनसभाः कृत्वा मतदानाय जनाः निवेदिताः। करहल मध्ये अमित शाहः उक्तवान् यत् SP इत्येतस्य अर्थः सम्पत्ति संग्रहणम् अपि च परिवार सदस्येभ्यः सत्ताप्रदानं। तत्रैव मुलायम सिंह यादवः अपि करहले पुत्राय अखिलेशाय मतदानं याचितवान्। उत्तर प्रदेशस्य सिकोहाबादे केंद्रीय गृहमंत्री अमित शाह उक्तवान् यत् सपादलं बसपादलं जनतया सह केवलं मिथ्या वचनानि करोति। भवतः शासने तु न कदापि निःशुल्क विद्युत् वितरणम् अभवत्, तर्हि कथं निःशुल्कं विद्युत् वितरणं करिष्यति? फिर से सपा की सरकार आएगी तो अखिलेश बाबू कहते हैं 200 यूनिट बिजली फ्री देंगे। अरे अखिलेश भाई, आप तो बिजली ही नहीं दे पाते थे, 200 यूनिट की क्या बात करते हो? आप तो बिजली ही नहीं दे पाते। मित्रों, हमने 2,60,00,000 घरों में LED के बल्ब पहुंचाए हैं। उत्तर प्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः झांसी नगरे एकस्यां जनसभायां समाजवादी दलं कट्वालोचितवान्। तेनोक्तं यत् नाम समाजवादी, कार्यं तमंचावादी, चिन्तनं च परिवारवादी।
तेनारोपितं यत् सपा शासनकाले निर्धनजनानाम् आजीविकावृत्तिः अपि बाधिता आसीत्। समाजवादी पार्टी की सरकार ने गरीबों के पेंशन रोक दिया था, दिव्यांगजनों का पेंशन, विधवा महिलाओं का पेंशन, निराश्रित महिलाओं का पेंशन, बुजुर्गों का पेंशन इन्होंने रोक दिया था। भारतीय जनता पार्टी की सरकार प्रदेश में वर्तमान में 1 करोड़ दिव्यांगजन, विधवा महिलाएं और वृद्धजनों को 12,000 रुपए सालाना पेंशन उपलब्ध करा रही है। महाराष्ट्रस्य मुख्यमन्त्रिणा उद्धव ठाकरे वर्येण प्रधानमन्त्रिणः नरेन्द्र मोदिनः प्रशंसा कृता। तेनोक्तं यत् प्रधानमन्त्री प्रधानसेवकः अस्ति। महाराष्ट्राय साहाय्यं प्रदानार्थम् उद्धव ठाकरे वर्येण मोदिनः धन्यवादः ज्ञापितः। तेन इदमपि उक्तं यत् राजनीतिकमतभेदान् विहाय समाजस्य प्रत्येकवर्गस्य जनानां सेवा उभयोः दलयोः संयुक्तप्रतिबद्धता अस्ति। हमारा कर्तव्य है जनता की सेवा करें और प्रधानमंत्री तो अपने आप को प्रधानमंत्री कहते नहीं, प्रधान सेवक कहते हैं और सचमुच उनको भी मैं धन्यवाद देना चाहता हूँ। ठीक है, राजनीति एक जगह होती है, वो होनी चाहिए नहीं होनी चाहिए अलग बात, लेकिन जनता की सेवा उसे हमें प्राथमिकता देनी चाहिए और इसलिए मैं आपको फिर से एक बार धन्यवाद देना चाहता हूँ। आप तो साथ में खड़े हो, इस बार भी आपने सहायता की है और आगे जाकर जो चीज मैंने अनाउंस करनी चाहिए जो आपने की महाराष्ट्र के लिए हम क्या करना चाहते हैं, तो आपको मैं धन्यवाद देना चाहता हूँ। विदेश मंत्रालयेन यूक्रेन देशस्य स्थितेः विषये उक्तं यदा परामर्श समितेः निर्माणं भवति तदा एतस्य विशेषावधानं भवति यत् कस्यापि देशस्य प्रशासनं स्वनागरिकाणां साहाय्यं कथं कर्तुं शक्नोति। केन्द्रप्रशासनं यूक्रेन देशे स्थितानां भारतीय नागरिकाणां छात्राणां च सहायतार्थं कटिबद्धमस्ति। This is a live issue. You would have seen developments being monitored by our embassy. They have issued advisories, in fact, a couple of advisories. We have set up control rooms. There's a control room at the embassy. There is a control room now functioning in the Ministry of External Affairs. We also have a 24/7 helpline. As you specifically referred to evacuation, I don't think any decision on evacuation has been taken. Our embassy continues to function normally and provide services to Indian nationals in Ukraine. वाराणसी स्थिते सम्पूर्णानंद संस्कृत विश्वविद्यालये भारत सर्वकारस्य सूचना प्रसारण मंत्रालयान्तर्गतम् एकं मतदाता जागरूकताभियानम् आयोजितम्। विश्वविद्यालयस्य कुलपतेः प्रोफेसर हरेराम त्रिपाठी महोदयस्य नेतृत्वे एतस्मिन् मतदाता जागरूकताभियाने संस्कृत विश्वविद्यालयस्य कार्मिकैः, शिक्षकैः, छात्रैः सर्वैः 100% मतदानं कर्तुं संस्कृतभाषायां शपथग्रहणं विहितम्। हम सम्पूर्णानंद संस्कृत विश्वविद्यालयस्य कुलपतिः अस्मि। तत्र 100% मतदानं भवेत् तदर्थं वयं जागरूकाः स्मः। सम्पूर्णानंद संस्कृत विश्वविद्यालयस्य छात्राः, अधिकारिणः, कर्मचारिणः, अध्यापकाः सर्वे सम्मिल्य इदानीं प्रतिज्ञां कृतवन्तः यत् सम्पूर्णानंद संस्कृत विश्वविद्यालय पक्षतः च सर्वे मतदातारः 100% मतदानं कुर्युः इति। भारत वेस्टइंडीज देशयोः मध्ये तिसॄणां 20-20 स्पर्धानां श्रृङ्खलायाः द्वितीया क्रीडा अद्य कोलकातायां क्रीडिष्यते। प्रथमा स्पर्धा भारतीय दलेन विजितम् आसीत्। एतां स्पर्धां विजित्य भारतीय दलं श्रृङ्खलां जेतुं प्रयत्नं करिष्यति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।